ॐ श्रौत्रार्हन्ति जनिरूण्यैर्महर्षिबृहर्दिवं तोष्टूज्यमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भ्वादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 13 पाठाः गतपाठः प्रवृत्तः। अस्मिन् 13 पाठे तत्र अस्माभिः सर्वादौ तावत् हलादिश्शेषः इति सूत्रं पठितं। तत्र उक्तम् अभ्यासस्य आदिः हल् शिष्यते अन्यहलः लुप्यन्ते इति। ततः भूव भूव अ इत्यवस्थायाम् अभ्यासे यः आदिः हल् भवति भकारः सः शिष्टः भवति। अन्यः यः हल् तत्र दृश्यमानः वर्तते बकारः तस्य तु लोपः भवति। तत्र च विशिष्टार्थः नाम सूत्रार्थः यः कृतः तस्य विशिष्टाभिप्रायः अपि अस्माभिः दृष्टः। क्वचित् धातुषु आद्यः हल् न भवति, स्वरः एव भवति, एवं खलु। तर्हि सः स्वरः यः भवति सः तु तथैव तिष्ठति। यदि तत्र स्वरः आद्यः वर्तते, हल् आद्यः नास्ति, तर्हि अचः परतः अपि यदि तत्र हल् अथवा हलः वर्तन्ते तेषां लोपः भवति। यथा अत् इति धातुः, तत्र अत् इत्यत्र तकारस्य लोपः भवति, अकारः एव अवशिष्यते। कुतः? तस्य अभ्यासस्य आदिः हल् नास्ति, आदिः स्वरः वर्तते, एवं खलु। अतः इदं तत्र अवधानं वयम् अग्रे करिष्यामः इति उक्तमेव। ततः तत्र अग्रे सूत्रं पठितम् अस्माभिः। ह्रस्वः, तस्य अर्थः दृष्टः। अभ्यासस्य अचः ह्रस्वः स्यात् इति। अतः भू भूव अ इत्यत्र अभ्यासः यः भू तस्य ह्रस्वः कृतः, भू भूव अ इति लब्धम्। तदनन्तरं भवतेरः इति यत् सूत्रं वर्तते, तेन सूत्रेण तत्र नाम भवतेः अभ्यासस्य उकारस्य अह स्यात् लिटि इति यः अर्थः अस्माभिः लब्धः, तमर्थं पुरस्कृत्य अस्माभिः तत्र ह्रस्वविधानं कृतम्। एवं नैव, ह्रस्वस्य अकारविधानं कृतं। तर्हि भूव अ इत्यवस्थायाम् अभ्यासे यः उकारः तस्य उकारस्य स्थाने अकारः तत्र कृतः। भ भूव अ इति स्थितिः लब्धा। भ भूव अ इत्यवस्थायां ततः तत्र जष्ट्वविधायकं सूत्रम् अस्माभिः आरब्धम्। अभ्यासे चर्चा इति। तस्य सूत्रस्य अर्थः दृष्टः। अभ्यासे झलाञ्चरः स्युः जशश्च, नाम अभ्यासे यदि झलवर्णाः वर्तन्ते तर्हि तेषां झलवर्णानां स्थाने चरवर्णाः भवन्ति, जशश्च, जश इत्येते चापि वर्णाः तत्र भवन्ति, एवं खलु। ततः झषां जशः खयाञ्चरः, नाम तत्र स्फुटः अर्थः ज्ञातः। यतोहि झलवर्णेषु झषवर्णाः अपि भवन्ति, खयवर्णाः अपि भवन्ति। तत्र साम्यात् आन्त्रतम्यात् झषां जषवर्णाः भवन्ति, अर्थात् झषवर्णानां स्थाने जषवर्णाः भवन्ति, खयवर्णानां च स्थाने चरवर्णाः भवन्ति इति अस्माभिः ज्ञातं। तत्र च झषवर्णेषु जषवर्णाः अपि भवन्ति, खयवर्णेषु चरवर्णाः अपि भवन्ति। तर्हि यदि अभ्यासे यदि जषवर्णाः एव सन्ति तर्हि तेषां स्थाने
तत्प्रकृतिकाः जशः एव भवन्ति। अभ्यासे यदि चरवर्णाः वर्तन्ते तर्हि तेषां स्थाने चरवर्णाः एव भवन्ति। पर्जन्यवल्लक्षणप्रवृत्तिः पर्जन्यवल्लक्षणप्रवृत्त्या इति तत्र उक्तं। तत्रापि प्रकृतिजशां जशः प्रकृतिचरां प्रकृतिचरः भवन्ति इति विवेकः। एवं रीत्या तत्र अर्थः ज्ञातव्यः इति। कुतः आन्तरतम्यात् इत्युक्तम्। नाम सादृश्यात्। आन्तरतम्यं नाम सादृश्यं। तद् विस्तरेण गतपाठे अस्माभिः व्याख्यातौ पठितमेव। तर्हि एतावान् विषयः अस्माभिः अत्र पाठे पठितः। अयञ्च पाठः तत्र अस्माकं क्रमे भुवादिप्रकरणस्य 13 पाठः प्रवृत्तः। अधुना तावत् भुवादिप्रकरणस्य अस्य अस्माकं क्रमे तत्र 14 पाठः अग्रे भवति आरब्धः। एवं खलु तत्र 14 पाठस्य आरम्भात् पूर्वं गतपाठस्य अन्ते व्याख्यायाः काः पङ्क्तयः अस्माभिः स्पृष्टाः, क्व च व्याख्यायां स्मः इत्येतदर्थं व्याख्यायाः 2 पङ्क्तयः पठ्यन्ते। तत्र उक्तम् आन्तरतम्यादिति झषां जषां च घोषसंवारनादप्रयत्नसाम्यं खयां चरां च श्वासाघोषविवारप्रयत्नसाम्यं तत्तद्वर्ग्याणां तत्तद्वर्ग्याः आदेशाः इत्यत्र तु स्थानसाम्यं नियामकं बोध्यम् इति एतावान् भागः तत्र पठितः। अग्रे उक्तं तथा च प्रकृतेः अभ्यासभकारस्य बकारे सति बभूव इति स्थितिः। तर्हि अभ्यासे कः अस्ति? भकारः। आम्, तर्हि पश्यन्तु, अभ्यासे यः भकारः वर्तते, नाम इतः इदानीं पङ्क्तिः आरब्धव्या वर्तते अस्मिन् पाठे तथा च प्रकृतेः इति। तथा च प्रकृतेः अभ्यासभकारस्य बकारे नाम भ भूव इत्यत्र अभ्यासः भ इत्येवं रूपेण लब्धः किल अस्माकं सविधे। तर्हि तत्र इदमुच्यमानं वर्तते नाम अभ्यासभकारस्य बकारे। एवं खलु अभ्यासः यः जश्वर्णः, जषि अपि झषवर्णः, तस्य झषवर्णस्य स्थाने जष्ट्वेन जबगडद नाम स्थानसाम्यात् बकारः आगच्छति। ब भूव अ इति स्थितिः लभ्यते। एवं खलु ततः कथयति इति स्थिते अचिष्णुधातु भ्रुवान् योरिवङ् इति ओङादेशमाशङ्क्य आशङ्कितुमाह। इदानीम् अत्र भिन्नः विषयः आरभ्यते। भिन्नः नाम एतत् सम्बद्धः एव वर्तते, परन्तु एतेन व्याजेन काचित् विशिष्टा व्यवस्था अस्माकं कृते बोधयितुम् आरभ्यते ग्रन्थकारेण। अतः तत्र अवधानम् अधुना करिष्यामः। एवं खलु तत्र उक्तं तत्र उच्यते, परन्तु किं नाम अत्र किम् उक्तवान्? अचिष्णुधातुभ्रुवां योरिवङ् इत्यनेन इति उमङादेशम् आशङ्कितुमाह। अचिष्णुधातुभ्रुवां योरिवङ् इति सूत्रम् अस्माभिः पूर्वं पठितं वर्तते। तस्य सूत्रार्थः बुद्धौ स्यात्। सम्यक्। तच्च सूत्रं षष्ठाध्यायस्य चतुर्थपादस्य 74तमं सूत्रं वर्तते इत्यपि बुद्धौ स्यात्। समीचीनं। तत्र
नाम तत्र बभूव अ इत्यत्र उवङादेशः कदा भवितुमर्हति? यदि वुक् न स्यात्। वुकः अभावे का स्थितिः लभ्येत? बभू अ। चिन्तयन्तु, वुक् इति नास्ति यदि, का स्थितिः? बभू अ। एवं खलु? भू इत्यस्य उवङ् स्यात् यदि, तर्हि का स्थितिः स्यात्? ब भुव अ। तर्हि किं रूपं स्यात्? ब भुव इति अनिष्टं रूपं स्यात्। बभुव रूपं बभुव इति अपेक्षितं वा? न खलु? रूपं तु बभूव एवं रीत्या अपेक्षितं वर्तते। तर्हि कः सः उपायः आश्रयणीयः येन बभुव इति न स्यात्? उपायः तु पश्चात्। आदौ उवङादेशः कथं प्राप्तः इति प्रश्नः महान् अस्ति अत्र। भोः, भवान् कथयति वुक् यदि न स्यात्, कथं न स्यात्? वुक् कथं न स्यात् इत्येतत् कथं न स्यात् तदेव अग्रे द्रष्टव्यं वर्तते अस्माभिः। यतोहि वुक् यदि न स्यात् तर्हि अपि अचिष्णुधातु, तर्हि एव अचिष्णुधातुपूर्वाङ्योर्यो इत्यनेन तत्र उवङादेशः खलु भविष्यति। एवं खलु? अन्यथा कथम्? वा न वा? अतः अयं वुक् अत्र कथं नास्ति, कथम् अत्र वुकः अप्राप्तिः दर्श्यते तद्विषये तदपि ज्ञातव्यं वर्तते। तस्य अप्राप्तौ अचिष्णुधातुपूर्वाङ्योरिवङो इत्यनेन उवङ् स्यात्। उवङः प्राप्तिः अपि दर्शनीया वर्तते। ततः परं प्रकृते उवङः निवृत्तिः अपि, निवृत्तेः उपायाः अपि, वुकः अत्र स्थितेः, उवङः च निवृत्तेः उपायाः अपि अस्माभिः अग्रे पठिष्यन्ते। सम्यक्। अतः तत्र कथयति, उवङादेशम् आशङ्कितमाह सूत्रमस्ति तत्र, असिद्धवदत्राभात् इति। समीचीनं। तत्र एतत् सूत्रकारणादेव आदौ स्पष्टं नाम किम् अस्माभिः अग्रे पठिष्यते तदादौ एव वदामि। एतत् सूत्रकारणादेव प्रकृते उकः निवृत्तिः, उवङः च प्राप्तिः जायमाना जायते इत्यस्य विषयः। तर्हि कथं तद् इत्येतत् इदं सूत्रं पठित्वा ज्ञास्यते। सूत्रस्य पदच्छेदः असिद्धवत् इति प्रथमं पदं भवति। इदं पदम् अव्ययपदं भवति। वति प्रत्ययान्ताः शब्दाः अथवा वति प्रत्ययान्तानि शब्दरूपाणि अव्ययानि भवन्ति इति तद्धितेषु अस्माभिः विस्तरेण पठितं वर्तते, अव्ययप्रकरणे च। अस्तु। आभात् नैव, द्वितीयं पदं वर्तते अत्र। अत्र इत्यपि अव्ययं वर्तते। त्रल् प्रत्ययान्तानामपि अव्ययत्वं। ततः आभात् इत्यस्ति अग्रे। तृतीयं पदम् इदं पदम् अत्रापि पदद्वयम्। आ इति एकं पदं वर्तते, भात् इति पृथक् पदं वर्तते। आ इति अपि अव्ययं भवति। भात् इति पञ्चम्यन्तं वर्तते। अत्र आङ्गासः कः समासः भवति, सः समासविषयः अपि अस्माभिः नैव, विभक्तिः, पञ्चमी विभक्तिः, एवं खलु? तत्र आङ् मर्यादावचने इति तु समासविधायकं प्रायः सूत्रं। तत्र च विभक्तिः, पञ्चमी विभक्तिः आङ् मर्यादाभिविध्योः इति अस्माभिः विभक्ति
प्रकरणे पठितम् आङ्मर्यादावचने इत्यपि अस्माभिः समासविषयः पठितः इति चिन्तयामि। नैव आङ्मर्यादावचने इत्यत्र तु कर्मप्रवचनीयविषयः अस्ति। आङ्मर्यादाभिविध्योः इत्यस्य विभक्तेः विषयः। तत्र आङ्ः योगे तत्र मर्यादार्थः अभिविध्यर्थो वा यदा जायमानः भवति तदा पञ्चमी भवति। अतः एव आभात् इति तत्र उच्यते। यद्यपि अत्र सूत्रे पृथक्तया आभात् इति पृथक्तया पदपरिगणनं नास्ति। मूलसूत्रे यदा वयं पश्यामः तत्र आभात् इति एकमेव पदं दृश्यते। तथापि नाम समासः कृतः यद्यपि तत्र समासे सति नाम अव्ययीभावसमासः अत्र भवति। एवं खलु समासः कृतः यदि तर्हि अपि प्रकृते अव्ययीभावसमासकारणात् नाव्ययीभावादतोऽन्तु पञ्चम्याः इत्यनेन सूत्रेण पञ्चम्याः श्रवणं भवितुमर्हत्येव, क्लेशो नास्ति। विशेषस्तु व्याख्यात्र वक्ष्यते। अस्तु, व्याख्याता कथयति षष्ठस्य चतुर्थे पादे इदं सूत्रम्। एतावता पदच्छेदविषये एव अस्माभिः चर्चा कृता। कथयति षष्ठाध्यायः यः वर्तते तस्य षष्ठाध्यायस्य चतुर्थः पादः यः वर्तते तस्मिन् चतुर्थे पादे इदं सूत्रं भवति। वयं पश्यन्तः अपि स्मः 22तमं सूत्रं तत्रापि भवति इदम्। अग्रे कथयति स्नानलोपः इति सूत्रात् पूर्वं पठितम्, तस्मात् पूर्वमिदं पठ्यते। तत्रत्यः सूत्रक्रमः कथं भवति? षष्ठाध्यायस्य चतुर्थपादः इत्युच्यते खलु, तत्रापि 22तमम् इदं सूत्रम्। असिद्धवदत्राभात् स्नानलोपः अनिदिताङ्हलोपधायाः इति दण्डसञ्जसंज्ञांशपि इत्येवं रीत्या सूत्राणि वर्तन्ते। स्नानलोपः इति किमर्थं स्मर्यमाणः वर्तते व्याख्यात्र? किमपि प्रयोजनमस्ति वा? नाम ततः प्राक्तनमिदं सूत्रमिति विशेषेण कुतः कथयन्नस्ति? स्नानलोपः किमुच्यते? श्नमः परस्य नस्य लोपः स्यात् इन्धे इति क्रियापदं साध्यते तत्र। अस्तु, पश्यामः किमर्थमत्र ततः प्राक्तनमिदं सूत्रमिति वदन्नस्ति। किमपि प्रयोजनं स्यात् इति वदिष्यति, अन्यथा सूत्रस्य स्थलं स्मारयितुम् एव केवलं तथा वदन्नस्ति इति वा तत्र अस्माभिः द्रष्टव्यम्। एवं खलु। कथयति आभात् इति अभिविधौ आङ्। आङ् अत्र यः प्रयुक्तः वर्तते सः अभिविध्यर्थे वर्तते। अभिविधिः मर्यादा उभयोः च अर्थः अस्माभिः असकृतश्रुतः वर्तते। एवं खलु। मर्यादा तेन विना, अभिविधिः तेन सह। सरलतया तत्र कारकेषु उच्यते। मर्यादा तेन विना, अभिविधिः तेन सह। कथयति भस्य इति अधिकारम् अभिव्याप्य इत्यर्थः। एवं खलु। नाम भाधिकार तत्र भस्य इति अधिकारः उच्यते। षष्ठाध्यायस्य चतुर्थपादस्य 39 अथवा 29 सूत्रं भवति 129। किं भस्य तस्य च अधिकारः क्व यावत् भवति इति चेत् पादस्य समाप्तिं यावत् भवति। एवं खलु। कस्य? भ इत्यस्य अधिकारः। तर्हि कथयति व्याख्याता भस्य इति अधिकारम् अभिव्याप्य इत्यर्थः। असिद्धवदत्राभात् इत्यनेन यदुच्यमानं वर्तते अस्य क्षेत्रं भस्य अधिकारं यावत् भवति। भस्य अधिकारः क्व यावत्? भस्य अधिकारः पादपरिसमाप्तिं यावत् वर्तते।
पादस्य समाप्तिं यावत् भस्य इति अधिकारः गच्छति। एवं खलु? तर्हि असिद्धवदत्राभात् इत्यनेन यत् कार्यं करिष्यते, नाम असिद्धवत्वं वक्ष्यते, तदिदम् असिद्धवत्वं भाधिकारस्य समाप्तिं यावत् वर्तते इति भावः। अर्थात् इतः आरभ्य, कुतः आरभ्य? चतुर्थाध्यायस्य षष्ठाध्यायस्य चतुर्थपादस्य 22सूत्रादारभ्य पादान्तं यावत् तदेव कथयति। बाधिकारश्च आपादपरिसमाप्तेरिति सिद्धान्तः। एवं खलु? चतुर्थाध्यायस्य समाप्तिं यावत् समासान्ताः अपि तत्र सर्वेपि अन्तर्भवन्ति। नैव, समासान्तः तु पञ्चमाध्यायस्य चतुर्थपादस्य विषयः अस्ति। न तन्न। तर्हि अत्र सर्वोऽपि नाम सर्वः अपि चतुर्थः पादः यः वर्तते इतः आरभ्य, कुतः आरभ्य? असिद्धवदत्राभात्। तत्र कार्यं तावत् क्षेत्रम् अस्य सूत्रस्य भवति। कस्य? असिद्धवदत्राभात् इत्येतस्य। तदेव उक्तवान्, बाधिकारश्च आपादपरिसमाप्तेः इति सिद्धान्तः, नाम इति कश्चन सिद्धान्तो वर्तते। तथा च आपादपरिसमाप्तेः इति लभ्यते विहितं कार्यम् इति शेषः। विहितं कार्यं किं? प्रकृते। यद् असिद्धवत्वम् अत्र उच्यमानं नैव तत्र समग्रैः सूत्रैः यत् कार्यं विधीयते इति। एवं खलु? तद् असिद्धं भवति, तद् वक्ष्यते। परन्तु आपादपरिसमाप्तेः इति लभ्यते विहितं कार्यं। वस्तुतः कार्यं तु सूत्रैः अग्रे विधास्यते, परन्तु एतेन सूत्रेणापि किञ्चित् कार्यं विधीयमानमेव अस्ति खलु। असिद्धवत्वम् उच्यमानं वर्तते। अस्तु, पश्यामः अग्रे किं कथयति। नाम व्याख्याता यत् कथयन् अस्ति विहितं कार्यम् इति शेषः, तत् विहितं कार्यं नाम सूत्रैः, नाम अग्रे समग्रेऽपि पादे उक्तैः सूत्रैः यत् कार्यं विधीयते तद्वा, अथवा भिन्नं वा कार्यम्, अथवा असिद्धवत्वम् इति यत् कार्यम् अत्र उच्यमानं वर्तते तद्वा कार्यम् अत्र व्याख्यात्र उच्यमानं वर्तते इति। सम्यक्। अस्तु, अग्रे कथयति किमारभ्य इति आकाङ्क्षायाम् उपस्थितत्वात् अस्मादेव सूत्रात् ऊर्ध्वम् इति लभ्यते। एवं खलु? नाम आभात् इति अभिविधौ तत्र आङ् प्रयुक्तः। भा इति अधिकारस्य समाप्तिः यावत् पर्यन्तं भवति तावत् पर्यन्तं, परन्तु कुतः आरभ्य तदेव कथयति। किमारभ्य अर्थात् कुतः आरभ्य इति आकाङ्क्षा यदा उपस्थिता भवति तदा उपस्थितत्वात् अस्मादेव सूत्रादारभ्य, नाम यत्र इदं वचनम् उक्तं वर्तते, क्व आभात् असिद्धवत् अत्र आभात्, तर्हि अस्मादेव सूत्रात् ऊर्ध्वम् अथवा अस्मादेव सूत्रात् आरभ्य इति अर्थः लभ्यते इति भावः। ततश्च कथयति स्नान्नलोपः इत्यारभ्य आपादपरिसमाप्तेः विहितं यदाभीयं तत्कार्यम् आभीयं कार्यं तत् असिद्धवत् भवति इति अर्थः लभ्यते। अतः स्नान्नलोपः इति स्मारितवान् व्याख्याता पूर्वम्, अर्थात् स्नान्नलोपः इत्यतः पूर्वम् इदं सूत्रं वर्तते। तर्हि इतः आरभ्य, नाम इतः अग्रे यत् सूत्रं वर्तते तत्सूत्रादारभ्य पादसमाप्तिं यावत् तदेव कथयति। ततश्च स्नान्नलोपः इति आरभ्य आपादसमाप्तेः विहितं यद् आभीयं कार्यं, नाम आपादसमाप्तेः विहितं यद् आभीयं बाधिकारे यद्भवं तद् आभीयम् इत्युच्यते।
तत्र च तानि सर्वाणि अपि सूत्राणि अन्तर्भवन्त्येव। कथयति आभियं कार्यं तत् असिद्धवद् भवति। एवं खलु असिद्धवत्वं प्राप्नोति इति। एवं खलु। ततः अग्रे कथयति प्रवृत्तम् अपि अप्रवृत्तवद् भवति इत्यर्थः। अर्थः कः? नाम आभीयं कार्यं, वस्तुतः सर्वमपि आभीयमेव कार्यं वर्तते, मानवः सर्वमपि कार्यम् आभीयं कार्यमेव वर्तते। इतः आरभ्य कुतः आरभ्य असिद्धवदत्राभात् इत्यतः आरभ्य पादसमाप्तिं यावत्। एवं खलु। आभं भवम् आभीयम् अथवा आभे भवम् आभीयम् तृतीया सप्तम्योर्बहुलम् अपि यदि कुर्मः। एवं खलु। तत्र भवः इत्यस्मिन् अर्थे छप् प्रत्ययः, यतोहि आभ इति शब्दः वृद्धसंज्ञकः, अतः वृद्धाच्छः इति छप् प्रत्ययः भवेत् तत्र भवः इत्यस्मिन् अर्थे। अतः आभीयम् आभः नाम भाधिकारे किं भवति तत्र इति चेत् सूत्राणि वर्तन्ते। असिद्धवदत्राभात् इत्यतः आरभ्य श्नान्नलोपः इत्यादीनि पादपरिसमाप्तिं यावत् सूत्राणि वर्तन्ते। कथयति आपादपरिसमाप्तेः विहितं यत् आभीयं कार्यं तत् असिद्धवत् भवति, तस्य असिद्धवत्वं भवति। कथयति प्रवृत्तम् अपि अप्रवृत्तवद् भवति इत्यर्थः। नाम यत् प्रवृत्तं वर्तते तदपि अप्रवृत्तवद् भवति, नाम न प्रवृत्तम् इति वद् भवति। असिद्धं नाम किं? न सिद्धम् असिद्धम्, असिद्धत्वविषयश्च अस्माकं नूतनः नास्ति, पूर्वत्र असिद्धमिति वयं पठित्वा आगताः स्मः। किञ्च तत्र तु विशेषेण नियमः कृतः। किं? सपादसप्ताध्यायीं प्रति त्रिपादी असिद्धः, त्रिपाद्यामपि पूर्वं प्रति परशास्त्रम् असिद्धम् इत्युक्तम्। अत्र तथा नास्ति, इदम् अवधानम् अत्र कर्तव्यम्। अत्रत्य असिद्धत्वे तत्रत्य असिद्धत्वे च कश्चन भेदः अस्ति। अत्र भवन्तः आभीये अस्मिन् अधिकारे पूर्वं प्रति परशास्त्रम् असिद्धं भवति इति नास्ति, इति न चिन्तनीयम्। अत्र सर्वमपि आभीयं मिथः असिद्धं भवति। मिथः असिद्धं नाम तत्रापि स्पष्टतार्थम् अत्र बुद्धौ स्थापनीयम्, अथवा बुद्धौ स्थापयामः। यत् पूर्वं प्राप्तं भवति तत् असिद्धं भवति। पूर्वञ्च परशास्त्रमेव प्राप्नोति इति नास्ति आवश्यकम्। पूर्वं प्राक्शास्त्रमपि प्राप्तुं शक्नोति। परशास्त्रं तदपेक्षया नित्यशास्त्रं, तदपेक्षया अन्तरङ्गशास्त्रं, तदपेक्षया अपवादशास्त्रम्, इमानि शास्त्राणि मिथः नाम तस्य बाधं कृत्वा अत्र प्राप्नुवन्ति। एवं खलु। अतः आभीय एकम् अवधानं कर्तव्यं। यत् शास्त्रं पूर्वं प्राप्नोति तत् शास्त्रम् एव असिद्धं भवति। उदाहरणेषु स्पष्टीभविष्यति। प्रकृते उदाहरणं चापि अस्माभिः आरब्धमेव वर्तते। एवं खलु। कथयति अग्रे अधिकारसूत्रम् इदम् उत्तरत्र स्नान्नलोपः इत्यादौ प्रतिसूत्रम् उपतिष्ठते। नाम अग्रे स्नान्नलोपः इत्यादीनि सूत्राणि वर्तन्ते। तत्र विद्यमानं नाम षष्ठाध्यायस्य चतुर्थपादस्य समाप्तिं यावत् विद्यमानं यत् सूत्रं वर्तते तत्र प्रत्येकं सूत्रम् उपतिष्ठते। अयमधिकारः कः? स्नान्नलोपः। एवं खलु। ततः कथयति तथा च यत् सूत्रे इदम् अनुवर्तते तत् आभीये कार्ये कर्तव्ये इति लभ्यते। एवं खलु। नाम तत् आभीये कार्ये कर्तव्ये तत् आभीयम् असिद्धं भवति।
कथयति। एवञ्च श्नान्नलोपः इत्यादि तत्तत् आभीयं कार्यं श्नान्नलोपः इत्यादि आभीये कार्ये कर्तव्ये असिद्धवदित्यर्थः पर्यवस्यति। स्नानलोपः इत्यादि तत्तद् आभीयं कार्यं स्नानलोपः इति आभीये कार्ये कर्तव्ये नाम स्नानलोपः इत्यादि तत्तद् आभीयं कार्यं वर्तते। कार्यमेतत् अवगमनाय अर्धविरामं स्थापयितुं शक्नुवन्ति। आभीयं कार्यं वर्तते। स्नानलोपः इति आभीये कार्ये कर्तव्ये नाम इत्यादि आभीयकार्यं यदा कर्तव्यम् अस्ति कर्तव्ये असिद्धवत् इत्यर्थः। नाम तस्य असिद्धवत्वं भवति, असिद्धवत् भावः भवति। अतिदेशः अयं वर्तते। एवं खलु असिद्धत्वस्य अतिदेशः एतेन क्रियते। अग्रे कथयति अत्र इत्यनेन निमित्तसप्तम्यन्तेन अत्र इत्यत्र सप्तम्याः त्रल् वर्तते, तत्र निमित्तसप्तमी वर्तते। तु असिद्धीभवतः कार्यस्य यत् निमित्तं तन्निमित्तके कार्ये कर्तव्ये सति इति अर्थलाभात् समानाश्रये कार्ये कर्तव्ये सति इति लभ्यते। सूत्रे वक्ष्यते समानाश्रये तस्मिन् कर्तव्ये इति अर्थः कुतः लब्धः इति वक्ष्यते सूत्रे। तर्हि तत्र उच्यते अत्र इत्यनेन निमित्तसप्तम्यन्तेन नाम निमित्तसप्तमी तत्र आश्रिता वर्तते। तर्हि असिद्धि भवतः कार्यस्य नाम यत् कार्यम् असिद्धं जायमानं भवति, असिद्धं सिद्धं भवत् असिद्धि भवत् तस्य असिद्धि भवतः कार्यस्य यत् निमित्तं तन्निमित्तिके कार्ये कर्तव्ये सति इति एतादृश अर्थलाभात् समानाश्रये कार्ये कर्तव्ये सति इति अर्थः लभ्यते। नाम अयम् अर्थः एवं युक्त्या अत्र लभ्यते। एतत् सर्वं भाष्ये स्थितं, भवन्तः उदाहरणेषु अपि द्रक्ष्यन्ति। नाम द्वयोः कार्ययोः मध्ये किञ्चन एकं कार्यम् अथवा द्वयोः सूत्रयोः मध्ये किञ्चन एकं सूत्रम् असिद्धं भवति यत् प्रथमतया प्राप्तं भवति इति खलु उच्यते। परन्तु तयोः द्वयोः अपि आश्रयः समानः स्यात्, अर्थात् निमित्तं समानं स्यात्, समानमेव निमित्तम् अपेक्षितं स्यात्। निमित्तं समानं नास्ति तर्हि इदम् असिद्धवत्वं न भविष्यति। इदम् उदाहरणे द्रक्ष्यते। अयञ्च अर्थः अत्र इत्यनेन लभ्यते। सूत्रे यत् अत्र इति वर्तते तेन लभ्यते। तत् कथं लभ्यते तद् भाष्ये प्रतिपादितं वर्तते। एतत् सर्वं भाष्ये स्थितम्। ततः कथयति इत ऊर्ध्वम् इत्यादिना सूत्रार्थे तत्र उक्तं खलु पश्यन्तः स्मः वयम्। इतः ऊर्ध्वम् आपादपरिसमाप्तेः आभीयम् इति तत्तु उक्तमेव। नाम असिद्धवदत्रावहत् इत्यतः आरभ्य चतुर्थपादस्यास्य षष्ठाध्यायस्य चतुर्थपादस्यास्य समाप्तिं यावत् कथयति समानाश्रये तस्मिन् कर्तव्ये तदसिद्धं स्यात् इति। तस्मिन्नित्यस्य अर्थं कथयति आभीये कर्तव्ये सति इत्यर्थः। यतोहि अस्मिन् सूत्रे विद्यमानं सर्वमपि आभीयं वर्तते। अस्मिन् आभं यत् वर्तते, आभं नाम अस्मिन् बाधिकारे यत् सूत्रं वर्तते तत् प्रत्येकमपि सूत्रम् आभीयमेव वर्तते। एवं खलु। अतः आभीये कर्तव्ये सति इत्यत्र उच्यते। इदानीं प्रकृते सूत्रार्थः दृष्टः। समानाश्रये तस्मिन् कर्तव्ये तत् असिद्धं स्यात्। तत् नाम तत् किम् आभीयम् असिद्धं स्यात्। अत्र
इतोपि एकः विषयः बुद्धौ अस्माभिः स्थापनीयः। नाम समानाश्रये तस्मिन् कर्तव्ये तत् असिद्धं स्यात्। तत् असिद्धं स्यात् नाम तत् आभीयम् इत्युक्तं खलु, परन्तु किम् आभीयम्? प्रथमतया यत् प्राप्तम् आभीयम् इति सद्यः बुद्धौ स्थापयामः। उदाहरणेषु इतोपि स्पष्टतां वयं प्राप्स्यामः। समीचीनं। तत्र आदौ यत्र अस्य सूत्रस्य अपेक्षा अस्ति, एवं खलु, तानि उदाहरणानि अस्माकं पुरतः उपस्थापयन्नस्ति ग्रन्थकारः, व्याख्याता। प्रकृते तु अस्य प्राप्तिः जायमाना वर्तते। क्व? बभूव इत्यत्र। अस्य प्राप्तिः यदि जाता तर्हि वुक् यः वर्तते तस्य वुकः निवृत्तिरेव भविष्यति। उवङादेशः भविष्यति। उवङि सति तु इष्टं रूपं न लप्स्यते। बभुव इति अनिष्टं लप्स्यते, इष्टं न लप्स्यते, एवं खलु। अतः तत्र बभुव इति न, बभूव इत्येव अपेक्षितः, अर्थात् वुगागम एव तत्र अपेक्षितः। अतः सिद्धवदत्रावहात् इत्यस्य तत्र प्राप्तिः अस्ति। प्राप्तेः तु उपायः वक्ष्यते, अग्रे वार्तिकं वक्ष्यते, येन निषेधः अत्र करिष्यते। परन्तु वस्तुतः अस्य अपेक्षा क्व वर्तते? स्पष्टम् अस्ति, आभियाधिकारे एव वर्तते, परन्तु उदाहरणानि, कानिचन लक्ष्याणि वा जातानि स्युः, येन अस्य सूत्रस्य अर्थः अपि स्फुटः जातः स्यात्, अस्य सूत्रस्य प्रयोजनमपि अस्माकं स्पष्टं जातं स्यात्। तद्वा अस्माकम् अपेक्षितं स्यादेव खलु। अतः तत्र कथयति, एधिशाधीत्युदाहरणम्। एतदुदाहरणद्वये अस्माभिः असिद्धवदत्रावहात् इत्यस्य प्रवृत्तिः अवगन्तव्या वर्तते। सम्यक् तदर्थं द्वित्राणि सूत्राणि वर्तन्ते। तेषां सूत्राणाम् अर्थः अपि अस्माभिः सामान्येन अत्र द्रष्टव्यः। तत्र एधि इति यः प्रयोगः वर्तते, शाधि इति च यः प्रयोगः वर्तते, तयोः सिद्धिं, रूपसिद्धिम् आदौ पश्यामः। एधि इत्यत्र तत्र अस् भुवि इति धातुः भवति। सम्यक्। अस्य धातोः लोट् लकारे मध्यमपुरुषे एकवचने अयं प्रयोगः भवति। कः? एधि इति। तत्र कथयति, व्याख्याता कथयन्नस्ति। आं, तर्हि प्रक्रियाम् आरम्भात् यदि पश्यामः स्पष्टता भविष्यति। तत्र अस् धातोः लोट् इति प्रत्ययः विधीयते, तस्य स्थाने सिप् इति आदेशः भवति। तत्र शप् इति विकरणात् प्रत्ययः आगच्छति। नैव आगच्छति, परन्तु तस्य लोपः भवति। अधिप्रवृत्तिभ्यः शपः, एधसि, क्षन्तव्य अस् सि। तदनन्तरं प्रकृते सि यः वर्तते खलु, तस्य स्थाने हुझल्भ्यो हेर्धिः इत्यनेन सूत्रेण धि इति आदेशः भवति। ततः अपि पूर्वं सि स्थाने सेर्स्य पिच्च इत्यनेन सूत्रेण हि इति आदेशः भवति। का स्थितिः जाता? अस् हि। अस्य हि इत्यस्य स्थाने धि इति आदेशः भवति। का स्थितिः जाता? अस् धि। समीचीनम्। अधुना अत्र घ्वसोरेद्धावभ्यासलोपश्च इति एकं सूत्रं वर्तते। तेन सूत्रेण किम् उच्यते? घ्वसंज्ञकानाम् अङ्गानाम्
अस्तेश्च एकारादेशः भवति हौ परतः। हौ परतः इति उच्यते, नाम हि यदा परतः भवति तदा। एवं खलु? अस् इति यः वर्तते तस्य ए इति आदेशः भवति यदा हि परतः भवति। अतः अत्र अस्माभिः सि प्रत्ययस्य स्थाने हि इति आदेशः कृतः वर्तते खलु। तस्यामेव स्थितौ अस्य हि इत्यस्य स्थाने, एवं खलु? नैव, हि परतः सि इत्यस्य स्थाने यदा हि आदेशः कृतः तस्मिन् हौ परतः अस् इत्यस्य स्थाने ए इति आदेशः कर्तव्यः। ए हि इति सिद्ध्यति। तदनन्तरं घसोरेद्धावभ्यासलोपश्च इत्यनेन सूत्रेण यः अस् इति वर्तते तस्य स्थाने एत् इति आदेशः उच्यते। एवं खलु? ए धि एधि इति रूपं सिद्धं वर्तते, इति रूपं सिद्धं भवति। सम्यक्। एवमेव अपि च अत्र अवधानं कुर्वन्तु। हुझल्भ्यो हेर्धिः इत्यनेन हेः स्थाने धि इति आदेशः भवति। सम्यक्। अतः वस्तुतः प्रकृते घ्वसोरेद्धावभ्यासलोपश्च इति यत् सूत्रं वर्तते तेन सूत्रेण यत् एत्वं विधीयते तद् एत्वं पूर्वमेव विधेयं। व्याख्यातारं पश्यन्तु। अत्र घ्वसोरेद्धावभ्यासलोपश्च इति अस्तेः एत्वस्य, नाम अस् इत्यस्य स्थाने एत्वं विधीयते। शाहौ इति शास्तेः शाभावस्य च आभीयत्वेन सिद्धत्वात् हुझल्भ्यो हेर्धिः इति हेः धीत्वम् आभीयं प्रवर्तते इति। सम्यक्। अधुना शाधि इत्यस्य विषये अपि पश्यामः। अत्र उभयत्रापि सैद्धान्तिकी चर्चा पश्चात् कर्तव्या वर्तते। शाधि इत्यत्र कः धातुः भवति? शास् इति धातुः भवति। एवं खलु? तर्हि शाहौ इत्यस्ति एकं सूत्रम्। एवं किल? शाहौ इत्यनेन किमुच्यते? शासौ परतः, शासः हौ परतः शा इत्येवम् आदेशः भवति। नाम शास् इत्यस्मात् परतः यदा हि भवति तदा शास् इत्यस्य स्थाने तत्र शा इति आदेशः भवति। आकारान्तः सः आदेशः वर्तते। एवं खलु? कदा? यदा हि परतः भवति इति स्मर्तव्यं। सूत्रद्वयस्यापि निमित्तं किं वर्तते? हि इत्येव। घ्वसोरेद्धावभ्यासलोपश्च इति वा भवतु, शाहौ इति वा भवतु, शासु अनुशिष्टौ इति धातुः भवति, तस्य शास् इत्येव तत्र अवशिष्यते। अतः उभयोः यः कोऽपि वा धातुर्भवतु नाम, परन्तु द्वयोः अपि धात्वोः तत्र यः आदेशः कर्तव्यः वर्तते, नाम घ्वसोरेद्धावभ्यासलोपश्च इत्यनेन अस् इत्यस्य स्थाने ए इति आदेशः, अथवा शा इत्यस्य स्थाने शास् इत्यस्य स्थाने शा इति वा आदेशः। तदर्थं परतः कः अपेक्षितः? हि इति अपेक्षितः। हि परतः यदा भवति तदा एव तत्र अनयोः स्थाने एते आदेशाः भवन्ति। अस् सिप् अस् हि, तदनन्तरं घसोरेद्धावभ्यासलोपश्च इत्यनेन एत्वम् ए हि। सम्यक्। तदनन्तरं हि स्थाने धी भवति। केन? हुझल्भ्यो हेर्धिः एधि इति रूपं सिद्धं भवति। एवमेव शास् सिप् शास् हि केन? शासहौ। नैव नैव, सेर्ष्य पिच्च
सी स्थाने हि तु सेर् पिच्च इत्यनेन भवति शास् हि। इदानीं हि परतः लब्धः अतः कृत्वा प्रकृते घ्वसोरेद्धः क्षन्तव्यः। शाहौ इत्यनेन सूत्रेण तत्र शास् इत्यस्य स्थाने शा इति विधीयते। एवं खलु। इदानीं तत्रैव हुझल्भ्यो हेर्धिः इत्यपि सूत्रं भवति। तत्रैव नाम क्व षष्ठाध्यायस्य चतुर्थपादे एव एकाधिकशततमं सूत्रं भवति इदम्। इदानीम् एतेन कस्याम् अवस्थायाम् ए हि शा हि इत्यवस्थायां हुझल्भ्यो हेर्धिः इत्यनेन सूत्रेण हि इत्यस्य स्थाने धिः धि इति कर्तव्यः वर्तते। एवं खलु। हे हि इत्यस्य स्थाने धिः इति कर्तव्यः यदि, तर्हि अस् शास् इत्यनयोः तत्र झलन्तत्वम् अपेक्षितं भवति। यतोहि हुझल्भ्यो हेर्धि इति किं कथयति? हुधातोः परस्य अपि च झलन्तः यः धातुः वर्तते तस्माच्च परतः यः विद्यमानः भवति हि, तस्य हि स्थाने धि इति आदेशः भवति इत्युच्यते। सम्यक्। इदानीम् अस्माभिः अस् धातोः स्थाने ए इति आदेशः कृतः वर्तते किल? सम्यक्। तर्हि ए इति आदेशानन्तरम् अयं झलन्तस्तु नास्ति एव, यः हुझल्भ्यो हेर्धिः इत्यस्य कृते अपेक्षितः। एवमेव शास् इत्यस्य स्थाने शा इति आदेशः यः कृतः सः अपि झलन्तः नास्ति, सः तु आकारान्तः अधुना जातः वर्तते। तस्मात् परतः तर्हि हि स्थाने धि इति कथं स्यात्? एवं खलु। सी इत्यस्य स्थाने धिः इति कथं वा स्यात्? न खलु स्यात्। अतः तत्र उच्यते असिद्धवदत्राभात्। पश्यन्तु व्याख्याकारं किं कथयति? एधिशाधिः इत्युदाहरणम्। अत्र घ्वसोरेद्धः इति एत्वस्य शाहौ इति शास्तेः शाभावस्य नाम शास् धातुः तस्य स्थाने शाभावः नाम शा इति आदेशः यः वर्तते शाभावस्य आभीयत्वेन असिद्धत्वात् हुझल्भ्यो हेर्धिः इति हेः धित्वम् आभीयं प्रवर्तते इति। एवं खलु। अतः तत्र इदानीं पश्यन्तु, आदौ घ्वसोरेद्धः अभ्यासलोपश्च हुझल्भ्यो हेर्धिः इत्यनयोः तुलनां कुर्वन्तु। नाम तुलना नाम क्व आभीये एतत् सूत्रद्वयं वर्तते। घ्वसोरेद्धः अभ्यासलोपश्च इति 19-शततमं सूत्रं वर्तते। एवं खलु। हुझल्भ्यो हेर्धिः इति 100-100तमं सूत्रं वर्तते। वा न वा? तर्हि तत्र घ्वसोरेद्धावभ्यासलोपश्च इति यद्यपि आभीये परतः वर्तते, एवं खलु, परन्तु एत्वम् एतेन कदा क्रियते? एत्वम् एतेन तदैव क्रियते यदा हि परतः भवति, एवं खलु। अतः हि परतः यदा अस्ति तदा एव एत्वस्य प्रवृत्तिः भविष्यति। आदौ धि इति कुर्मः झलन्तमाश्रित्य, तदनन्तरं हित्वं कुर्मः इति चेत् कथं? तथा न सम्भवति खलु, वा न वा? अतः झलन्तावस्थायामेव एवं तत्र हुझल्भ्यो हेर्धिः इति यत्
वर्तते आभीयं यत् अष्टाध्याय्याः क्रमे पूर्वं वर्तते, तस्य कृते झलन्तता अपेक्षिता वर्तते, परन्तु ततः पूर्वं घसोरेद्धावभ्यासलोपश्च इत्यस्य प्रवृत्तिः भवति। तथा चेत् झलन्तत्वं न लभ्यते। झलन्तत्वं न लभ्यते तर्हि हुझल्भ्यो हेर्धिः इत्यस्य प्रवृत्तिः न भवति वा न वा? तर्हि किं कर्तव्यं? तर्हि घसोरेद्धावभ्यासलोपश्च इत्यनेन यः अस् इति धातोः स्थाने ए इति आदेशः विहितः तस्य असिद्धवत्वं वक्तव्यं। सर्वात्मना असिद्धम् इति न, असिद्धवत्वम् उच्यते। एवं खलु? अतः असिद्धवत्वे सति तत्र यः तत्र हुजल्भ्यो हेर्धिः इत्यस्य कृते इदानीं तत्र झलन्तत्वं लभ्यते, यतोहि एत्वस्य तु असिद्धवत्वं जातं वर्तते, झलन्तत्वं लभ्यते इति कृत्वा हि इत्यस्य स्थाने धि इति आदेशः अपि भवत्येव। एवं खलु? ततः शाहौ इत्यत्रापि चिन्तयन्तु। अत्र शाहौ इति पूर्वशास्त्रं वर्तते, हुझल्भ्यो हेर्धिः इति परशास्त्रं वर्तते। अतः अत्र पूर्वत्वं परत्वम् इत्यत्र विमर्शः न कर्तव्यः। आदौ कस्य प्राप्तिः अस्ति तस्य असिद्धत्वम् अत्र चिन्तनीयं। तर्हि पश्यन्तु, शाहौ हुझल्भ्यो हेर्धिः, प्रकृते उभयोः अपि कर्तव्यतायां शाहौ इत्यस्य प्रवृत्तिः आदौ भवेत् वा न वा? तत्र शास् इति यः धातुः वर्तते तस्मात् हि परतः अपेक्षितः। अतः शास् इत्यस्य स्थाने शा इति सिद्धं भवति, शा इति आदेशः सिद्धो भवति, शा हि। तदनन्तरं हुझल्भ्यो हेर्धिः इत्यस्य प्रवृत्तिः भवति, परन्तु कदा? एवं न भवितुमर्हति यावता अयं शा इति आदेशः असिद्धवत्वं न प्राप्नुयात्। प्राप्ते तु असिद्धवत्वे तत्र किं भवति चेत् झलन्तत्वं लभ्यते। शास् इति तथैव लभ्यते। झलन्तत्वं तु यदा लब्धं तदा इदानीं हुझल्भ्यो हेर्धि इत्यस्य कृते धि इति आदेशाय क्लेशः नास्ति। एवं खलु? अतः तत्र शाधि इति रूपं सिद्धं भवति। तर्हि अत्रापि पश्यन्तु, उभयत्रापि नाम यद् उदाहरणद्वयम् अस्माभिः दृष्टम्, उदाहरणद्वये अपि तत्र घसोरेद्धावभ्यासलोपश्च हुझल्भ्यो हेर्धिः इति स्यात्, शाहौ इति वा हुझल्भ्यो हेर्धिः इति स्यात्। अर्थात् घसोरेद्धावभ्यासलोपश्च हुझल्भ्यो हेर्धिः इत्यनयोः द्वयोः प्रसङ्गः स्यात्, शाहौ हुझल्भ्यो हेर्धिः इत्यनयोः द्वयोः वा प्रसङ्गः स्यात्। अत्र उभयत्रापि समानाश्रयः वर्तते, समानाश्रये एव कार्यं क्रियते, समानं निमित्तमाश्रित्येव कार्यं भवति। एवं खलु? घसोरेद्धावभ्यासलोपश्च इत्यस्य कृते अपि अस् धातुः अपेक्षितः, हुझल्भ्यो हेर्धिः इत्यस्य कृते अपि नाम घसोरेद्धावभ्यासलोपश्च इत्यस्य कृते तदेव हि परतः अपेक्षितः, अस् इति धातुरपि अपेक्षितः, हि परतः अपि अपेक्षितः। तदा एव अस् इत्यस्य स्थाने ए भविष्यति। हुझल्भ्यो हेर्धिः इत्यस्य कृते तु हि परतः अपेक्षितः एव अस्ति, यतोहि तस्य स्थाने एव एतेन धिः इति आदेशः कर्तव्यः वर्तते। एवमेव शाहौ इत्यस्य कृते अपि हि परतः अपेक्षितः, हुझल्भ्यो हेर्धिः इत्यस्य कृते अपि हि परतः अपेक्षितः। अतः समानाश्रयः वर्तते, समानं निमित्तम् एतेषां प्रकृते वर्तते। एवं किल?
समानाश्रयत्वं वर्तते यदि तर्हि सूत्रार्थं पश्यन्तु अधुना समानाश्रये तस्मिन् कर्तव्ये तदसिद्धं स्यात्। तदसिद्धं स्यात् नाम किम् असिद्धं स्यात्? घ्वसोरेद्धः इति वा हुझल्व्यवहेर्धिः इति वा? इत्येतत् घ्वसोरेद्धः शाहौ इति वा हुझल्व्यवहेर्धि वा इत्येतत् शाहौ इति। कथं हुझल्व्यवहेर्धिः अपि आभीयमेव वर्तते खलु, तस्य असिद्धत्वं कुतो न? वा न वा? हुझल्व्यवहेर्धिः इत्यपि आभीयमेव वर्तते, तस्य असिद्धत्वं कुतो न कथयामः इति चेत् असिद्धवत्वं तस्य प्रकृते वक्तव्यं यत् प्रथमतया प्राप्नुवन् भवति। यस्य च प्राप्तौ सत्याम् अपेक्षितस्य अन्यस्य आभीयस्य प्रवृत्तिः न जायमाना भवति, तस्य असिद्धत्वं भवति, असिद्धवत्वं भवति। एवं खलु? यद्यपि तत्र असिद्धवत्वं यद्वर्तते नाम उभयोरपि प्रवृत्तिः भवति यद्यपि। एवं खलु? पश्यन्तु, तर्हि अत्र प्रकृते वस्तुतः अन्ततः घुसोरेद्धः इत्यनेन यद् एत्वं कृतं तदपि अस्ति, हुझल्व्यवहेर्धिः इत्यनेन यद्धित्वं कृतं तदपि अस्ति, परन्तु धित्वविधये प्रकृते एत्वस्य असिद्धवत्वं वक्तव्यमेव, अन्यथा धित्वं न भविष्यति। एवमेव शाहौ इत्यनेन शास् इत्यस्य स्थाने यः शा इति आदेशः उक्तः सः यद्यपि भविष्यति, परन्तु हि स्थाने धीः इति वक्तव्यः, तर्हि शास् इत्यस्य स्थाने यः शा इति आदेशः विहितः तस्य असिद्धवत्वं वक्तव्यम्। एवं खलु? तर्हि प्रकृते एतद् उदाहरणद्वयं दृष्ट्वा इत्थं भासते किं यत् उभयोः अपि असिद्धवत्वकथनेन तथा प्रयोजनं नास्ति। यतोहि हुझल्व्यवहेर्धिः इत्यस्य असिद्धत्वेन किं प्रयोजनं, किमपि प्रयोजनं लप्स्यते वा? आदौ वयं धित्वं कुर्मः, झलन्तमाश्रित्य धित्वं कुर्मः उभयत्रापि। एवं खलु? तर्हि तद् यद् धित्वं वर्तते तद्धित्वमेव असिद्धं मत्वा परतः हि अस्ति, नाम धित्वं न जातं वर्तते, असिद्धवत्वं तस्य वर्तते, परतः धि अस्ति, तर्हि परतः हि अस्ति, नाम धित्वम् असिद्धं चेत् परतः हि अस्ति, अतः घ्वसोरेद्धः इति। अपि च शाहौ इत्येतस्य तदापि प्रवृत्तिः भविष्यत्येव, सत्यं खलु? उभयोः यदि असिद्धत्वम् उच्यते तदापि इष्टस्य सिद्धिः तु जायमाना एव अस्ति, परन्तु इदानीम् अत्र द्रष्टव्यं तद्भवति यत् समानाश्रये कर्तव्ये कस्य शास्त्रस्य प्रथमतया प्रवृत्तिः भवति इति, अथवा समानाश्रये कर्तव्ये यत् प्रथमं प्रवर्तते तस्य असिद्धत्वं वक्तव्यम् इति एषः विषयः अत्र युज्यते अपि वा न वा इत्यपि अस्माभिः अत्र चिन्तनं कर्तव्यं भवेत्। उभयोः अपि असिद्धत्वं कथयामः, तेन सर्वत्रापि मर्यादा रक्षिता भवति। यथा प्रकृते अस्माभिः दृष्टमेव, धित्वस्य असिद्धत्वं कुर्मः यदि, तर्हि एत्वं शात्वम् इति उभयं प्रवर्तते, अथवा एत्वस्य शात्वस्य च असिद्धत्वं कथयामः यदि, तर्हि धित्वं प्रवर्तते। एवं खलु? परन्तु व्याख्यात्रा किम् उक्तमस्ति तत् पश्यन्तु।
घ्वसोरेद्धावभ्यासलोपश्च इति एत्वस्य शाहौ इति शास्तेः शाभावस्य च आभीयत्वेन असिद्धत्वात् अनयोः एव उभयोः आभीयत्वेन असिद्धत्वम् उक्तं वर्तते, न तु हुझल्भ्यो हेर्धिः इत्यस्य। कथयति हुझल्भ्यो हेर्धिः इति हेः धित्वम् आभीयं प्रवर्तते, नाम अनयोः द्वयोः असिद्धत्वकारणात् इदमाभीयं प्रवर्तते। अस्तु, अत्र इतोपि अस्माभिः उदाहरणानि स्वीकर्तव्यानि वर्तन्ते, ततः मूलं प्रति पुनः प्रवेक्ष्यामः। अग्रे जङ्गहिः इति एकम् उदाहरणं प्रदास्यते, तद् वयम् अग्रिमे पाठे पठिष्यामः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति जणैरुण्णैर्महर्षिभिरहर्दिवं दोष्टुयमानोऽप्यगुणो विभृजेतेतरां। पूर्वार्धे कथिता स्तुते पञ्चमाध्यायवर्तिनः प्रत्यया कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च तत्र भुवादिप्रकरणस्यास्य 14 एषः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।